व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य द्विर्वचनेचि इति सूत्रस्य व्याख्यानं विद्यते। एतस्मिन् विषये पक्षद्वयम्। प्रथमः पक्षस्तु या सिद्धान्तकौमुद्यां प्रतिपादितः वर्तते द्वित्वनिमित्ते अचिपरे अजादेशो न स्यात्। अत्र द्विर्वचनेचि इति सूत्रे न पदान्तात् इति सूत्रात् न इत्यस्य अनुवृत्तिर्भवति। अचः परस्मिन् पूर्वविधौ इत्यत्र अचः इत्यस्य अनुवृत्तिर्भवति। स्थानिवत् इत्यस्य अनुवृत्तिस्तु न भवति किन्तु अचि इत्यस्य अनुवृत्तिर्भवति। तेन द्वित्वनिमित्ते अचि परे अजादेशो न स्यात्। स्थानिवदादेशः नल्विधौ इति सूत्रात् तत्र आदेशः इत्यस्य अनुवृत्तिर्भवति। द्वित्वनिमित्ते अजादेशो न स्यात् इति रूपेण अर्थः निष्पद्यते। अपरः पक्षः वर्तते यत् अचः परस्मिन् पूर्वविधौ इति सूत्रात् तत्र स्थानिवदादेशो नल्विधौ इत्यत्र स्थानिवत् आदेशः स्थानिवत् इति अनुवर्तते। तेन एतस्य भिन्नः अर्थः भवति। यतोहि अवचः परस्मिन् पूर्वविधौ इत्यत्र यः अनिष्टात् अचः पूर्वः वर्तते स्थानिभूतादचः, तो अनादिष्टात् स्थानिभूतादचः पूर्वत्वेन दृष्टस्य विधौ स्थानिवद्भावः भवति। द्वित्वं यद्वर्तते तर्हि अत्र साकचकस्यैव द्वित्वं भवति। तो साकचकस्य द्विर्वचनम् इति पूर्वविधित्वाभावात् अत्र स्थानिवद्भावस्य प्राप्तिः न भवितुमर्हति तस्मिन् स्थले। तर्हि अत्र अनेन द्विर्वचनेचि इति सूत्रेण स्थानिभावः विधीयते। अथापि निमित्तात् पूर्वम् इत्यस्मिन् पक्षे प्राप्तिः स्यात्। तथापि न पदान्त द्विर्वचन इति प्रतिषेध प्रसंगात् इदं पृथक्तया वचनं कृतं वर्तते। अत्र अचः परस्मिन् पूर्वविधौ यथा पूर्वमुक्तं स्थानिभूतजः पूर्वत्वेन कार्यस्थानिद्भावः भवति, द्विर्वचनं स्थानिभूतस्यापि भवति। अतः न एतानिष्ठा पूर्वस्य कार्यम् इति अचः परस्मित्यस्य अप्राप्तेः अत्र द्विर्वचनेचि इति सूत्रेण अत्र स्थानिवद्भावः भवति। तात्पर्यम् इत्थं वर्तते यथा चक्रुत इत्यत्र क्री धातोः लिट् लकारे प्रथम पुरुष द्विवचने तस् प्रत्ययस्य अतुस् आदेशः क्री अतुस् इत्यवस्थायां यदा यण् भवति तत् क्रतुस् इति भवति। अस्यावस्थायाम् अत्र एकाच्त्वाभावात् अत्र लिट् सूत्रेण अत्र द्वित्वं न भवितुमर्हति। तत्र अनेन द्वित्वनिमित्ते अचि परे अजादेशः स्थानिवत् स्यात् इति कृत्वा क्र इत्यस्यैव द्वित्वं स्यात्। अत्र तेन द्वित्वं कृत्वा अत्र क्र क्र च क्र इति भवति।
अत्र तेन चक्रतुः इति रूपं सिद्ध्यति एवं रूपेण तत्र समाहितम्। स एव प्रश्नः अत्र उपस्थाप्यते यत् एतत् सूत्रं निषेधसूत्रं नास्ति, अपितु अतिदेशसूत्रं वर्तते। भाष्यकारः तत्र कथयति आदेशे स्थानिवदनुदेशात् तद्वतो द्विर्वचनम्। यतो हि अत्र स्थानिद्भावस्य प्रसंगः चलति, तो आदेशे स्थानिवात् अनुदेशात् अर्थात आदेशे स्थानिवत् अनुदेशात्, अनुदेशात् प्रतिपादात् कथनात्, आदेशः स्थानिवत् भवति इति अनुदेशात् कथनात् अतिदेशात् तत्र द्वित्वं कस्य भवति, तद्वतः द्विर्वचनम्, अर्थात आदेशवतः एव द्विर्वचनं भविष्यति। भाष्यकारः प्रतिपादयति आदेशे स्थानिवदनुदेशात् तद्वतः किं वतः आदेशवतः द्विर्वचनं प्राप्नोति। आदेशवतः यः आदेशवान्, आदेशं लब्धम् अनेन सः आदेशवान्। एवं भूतः कः तत्र क्रतुः इत्यत्र क्रो इति तस्य स्थानिद्भावत्वेन अत्र अस्तमादाय क्रो इत्यस्य द्वितीये सति क्र क्र चक्र इति भवति। चक्र अतुः चक्रतुः इति रूपं जायते, एवं चक्र इत्यपि जायते। परन्तु तत्र कः दोषः एवं चेत् उच्यते, तर्हि दोषः कः स्यात् तत्र? चेत् इत्थं स्वीकार्य दोषः भवच्चेत् तर्हि सः दोषः मन्तव्यः। तत्र उच्यते तत्र अभ्यास रूपं न सिद्ध्यति। चक्रतुः चक्रुः इत्यत्र कथम अभ्यास रूपं न सिद्ध्यति? अत्र विषयेपि तत्र पक्षद्वयम् आयाति। एकः कार्यातिदेशपक्षः, एकश्च रूपातिदेशपक्षः। कस्मिन् पक्षे दोषः इति विचार्यते, तत्र कार्यातिदेश विषये पूर्वपक्षः वर्तते। कार्यातिदेशः अत्र उच्यते चेत् तर्हि अत्र अभ्यास संज्ञा न भवितुमर्हति। यतो हि चक्रुति तत्र यणादेशे कृते एकाचः विधीयमानं यद् द्विर्वचनं तत्र अनचकत्वात् तत्र प्राप्तं न स्यात्। अत्र स्थानिवद्भावात् यणयुक्तस्यैव स्थानिद्भावः भवति। तो तेन यणयुक्तस्य स्थानिद्भावात् अत्र तत्र यतो हि तत्र यदा क्री अतिस्थितः क्री क्रीत्वं भवति तदा प्रथम क्री इत्यस्य अभ्यास संज्ञा भवति। अभ्यास संज्ञा भवति, अनन्तरं तत्र अभ्यासे चरते चर्त्वादिकं भवति, उरति अत्वादिकं भवति। तेन सर्वम् अभ्यासोद्देश्यकं कार्यं सर्वं सिद्ध्यति। यद्यपि अत्रापि अभ्यास संज्ञा भविष्यति। यदा क क इति क्र क्र इत्युक्तं भवति तत्रापि अभ्यासे चर् चोकु इति कुत्वं कृते सति अत्र चक्रतु इति सिद्धित भवति। किन्तु अत्र किं भवति? अत्र अभ्यास रूपं न सिद्ध्यति। एतस्य तात्पर्यम् इत्थं वर्तते यत् स्थानिवत्वे द्विर्वचनं नित्यं तथापि यणपि नित्यः। यणपि नित्यः यतो हि कृताकृतसंज्ञर्विधिर्नित्यः। अत्र यणो यण अपि नित्यः, द्वित्वमपि नित्यः। तर्हि अत्र परत्वात् तत्र यणस् भवेत् इति नियमः। एतदभिप्रेत्य एव अत्र उक्तं वर्तते अभ्यास रूपं सिद्ध्यति। ननु अत एवं तत्र दोषः कश्चन कथितः वर्तते। वार्तिककारः तत्र अग्रे कथयति अजग्रहणं तु ज्ञापकं रूपस्थानिवद् भावस्य। अत्र कार्यातिदेशः नास्ति,
अपितु रूपातिदेशः वर्तते। तादृश रूपस्य अतिदेशः भवति, अतः क्रियरूपत्वं तत्र सिद्ध्यति इत्यर्थः। यदा अत्र भाष्यकारः कथयति अधिग्रहणं तु ज्ञापकं रूपस्थानिवद् भावस्य, रूपस्थानिवद् भावः भवति। कथं तत्र प्रतिपादयति भाष्यकारः, यद अयम् अधिग्रहणं करोति तद् ज्ञाप्यति आचार्यः रूपं स्थानिवद् भवति। अर्थात् द्विवचने चिति सूत्रे यत् अधिग्रहणं क्रियते तेन ज्ञाप्यते यत् अत्र रूपातिदेशः भवति। प्रश्नः भवति कथं कृत्वा ज्ञापकः, अर्थात् ज्ञापकस्य रूपं किं भवति? तदा उच्यते चेत् अधिग्रहणमत्र न क्रियते तर्हि घ्रा धातुः वर्तते, धमा धातुः वर्तते, तस्मात् यदा यङ् प्रत्ययः भवति घ्रा य धमा य इति जायते। अस्याम् अवस्थायां तत्र ईघ्राधमोः इति सूत्रेण अत्र इत्यस्य प्राप्तिर्भवति, तेन घ्री इति भवति, धिमि इति भवति। अत्र यदि अत्र रूपस्थानिभावः न स्यात् तर्हि अत्र अधिग्रहणम् अत्र आवश्यकं भवति, यतो हि अत्र द्वित्वं न भवितुमर्हति। यदि अत्र कार्यादेशः पक्षः भवति चेत् तर्हि तत्र कार्यस्य आदेशः क्रियते, तर्हि अत्र अधिग्रहणस्य आवश्यकता न भवति। अत्र घ्र य इत्यवस्थायां चेत् अधिग्रहणं न स्यात् तर्हि अत्र द्वित्यादिकार्यं न भवितुमर्हति। अतः अत्र अधिग्रहणं सार्थकं भवति। अतएव अत्र जघ्रियते ध्मीयते इत्यत्र द्विर्वचनेच इति सूत्रस्य आवश्यकता न भवति, अधिग्रहणं क्रियते तदा। अत्र अन्यथा अत्रापि निषेधः स्यात् या अत्रापि अतिदेशः स्यात्। अतिदेशे सति तत्र घ्रा इत्यस्य द्वित्वे सति जे घ्रायते इति रूपं स्यात्, जे घ्रियते इति रूपं न स्यात् रूपातिदेशे पक्षे। यतो हि यत्र रूपातिदेशे तत्तादृशस्य रूपस्य अतिदेशः भवति। भवत्येव अत्र दुर्वचनं भवति एव, रूपातिदेशस्यैव अत्र आवश्यकं भवति। यथा निन्यतु इत्यत्र णि प्रापणे धातुः वर्तते लट् लकारे, तत्र प्रथम पुरुष द्विवचने अतुस् इत्यत्र पूर्वम् इयाङ्गादेशे कृते, तदितो हि तत्र इयङ् आदेशः भवति नि अतुस् इत्यत्र, तो नियतु इति भवति। यदा रूपातिदेशः क्रियते तदा नि इति रूपे द्विवचने कृते सति नीनि अतुस् इत्यवस्थायाम् अत्र एर्णकार्य संयोग पूर्वस्य इति यणः तत्र इयङ् इत्यस्य बाधा भवति, तेन यण एव जायते, तेन निन्यतुः इति रूपं जायते, नियतुः इति रूपं नैव जायते। एवं रूपातिदेशस्य महत्त्वं वर्तते। रूपातिदेशपक्षे अधिग्रहणस्य आवश्यकता भवति। यदा तत्र रूपातिदेशः क्रियते तर्हि अत्र जिघ्रायते इति रूपं स्यात्, जिघ्रियते इति रूपं न स्यात्। यदा अधिग्रहणं क्रियते तदा एतस्य प्राप्तिरेव नास्ति, तदा तत्र इत्वे कृते सति द्वित्वादिकारे सति जे गृह्यते देधमीति इति रूपं सिद्ध्यति। तो एवं अत्र रूपातिदेश पक्षे अधिग्रहणं प्रयोजनं मत्वा तादृशं समाधानं कर्तुं शक्यते। तत्र उच्यते भवतु न, किन्तु रूपातिदेश पक्षेपि दोषः भवति। कुत्र भवति? तत्र गाङ्गः प्रतिषेधः। रूपातिदेश पक्षे यदा अधिपूर्वक तत्र धातु भवति, तत्र इङ् धातुः तस्य गाङ् आदेशः भवति, गाङ्गो लिट्। तो तर्हि तत्रापि यदा रूपातिदेशः क्रियते तत्र अधिजगे इति रूपस्य सिद्धिः न स्यात्। अत्र इवर्णाभ्यासता पर तत्र ईकारस्य उत्तम स्यात्, तत्र अधिजगे इति रूपस्य सिद्धिः न भवितुमर्हति। अतः तत्र गाङ्गः प्रतिषेधः कथनीयः।
इति कथनं वर्तते वार्तिककारस्य भाष्यकारस्य च। भाष्यकारः समाददाति तत्र आवश्यकता नास्ति, न वक्तव्य इत्यर्थः। गांग लिट इति द्विलकारकः निर्देशः तत् लिट लकारादौ इति भवति, अर्थात तत्र लकारादौ लिट परे गांगादेशः भवति, अर्थात लिट अवस्थायामेव लकार अवस्थायामेव तत्र गांगादेशः भवति। तस्मिन् सवे तद्वित्यादिकार्यं वर्तते। अतः तत्र अचि परत्वस्य अभावात् अत्र स्थानिक भावः न भवितुमर्हति इत्यर्थः। पुनः शृण्वन्तु। तत्र अधिपूर्वक इङ् धातुः लिट् लकारः गांग लिट् इति सूत्रेण लकारावस्थायामेव तत्र गांगादेशे लिट् इत्यत्र द्वित्वे अभ्यासाधिकारी कृते सति अधिजगा इत्यवस्थायां लिट् धातु तत्र लिट् धातुरनभ्यास एवं तत्र लिटस्थजोरेश्रेस् इत्यत्र तकारस्य एषि कृते अत्र आकारस्य लोपे अधिजग इति रूपं सिद्ध्यति। एवं भाष्यकारस्य तात्पर्यम्, अर्थात लकारावस्थायाम् एव भवति, तत्र ए अवस्थायां न भवति, अन्यथा अत्र दुर्वचनेच इति सूत्रेण तत्र रूपातिदेशः स्यात्। तद् रूपातिदेश रूपत्र दोषस्य सत्वात् अत्र तथा व्यवहारः कृतः वर्तते। अग्रे भाष्यकारः तत्र रूपातिदेशे पक्षे तत्र बहून् दोषान् तत्र दर्शयति। कृत्ये जन्त दिवादि नाम धातु शभ्यास रूपं न सिद्ध्यति। अत्र दोषा दीयते। कृति अचिकीर्तत, अत्र कृत धातुः वर्तते। कृत धातोः कीर्तयति एवं रूपं प्रभवति। अत्र स्वरूपं भवति कृति धातुः वर्तते। लुङ् लकारः अडागमः, अत्र लकारस्य स्थाने तिप् प्रत्ययः, अनन्तरं तत्र च्लि भवति। च्लि स्थाने निशेषो कर्तरि चङ् इति चङ् विधीयते। अकृत अणि इ अत इति भवति। अत्र तत्र अडेर्निटि त्रिणिकारस्य लोपे चङ् इति निदित्ते क्रीकी चिक्री इति भवति। चिकीर्त अत चिकीर्तत। अत्र यदा रूपातिदेशः क्रियते, यतोहि अत्र चङ् इति द्वितीयनिमित्तकः अच वर्तते, तस्मिन् परे कृत्यत्र ककारस्य रि इति स्यात्, तेन अच कीर्तत इति रूपं स्यात्, अच कीर्तत इति रूपं न स्यात्। यतोहि अत्र इर् वर्तते, तर्हि तस्य अभ्यासे तो अच कीर्तत इति स्यात्, अच कीर्तत इति न स्यात्। तस्माद् हेतोः अत्र तथा क्रियते। तो उरत् इति अत्वं स्यात्। तत्र अत्र किं भवति? अत्र इकारः वर्तते, तो कीर्त इति कीर्त इत्यस्य द्वित्वं, तो कीर्त कीर्त चिकीर्त इति स्यात्। एवमेव एजन्त धातुः जग्ले मग्ले, अत्र ग्लै धातुः म्लै धातुः वर्तते, अत्र आत्वं वर्तते। तो ग्ला ए म्ला ए इति भवति। अत्रापि लिट् लकारः ग्लै धातुः म्लै धातुः लिट् लकारः, तत्र प्रथम पुरुषे एकवचने त प्रत्ययः इत्यस्य एष भवति। ग्ला ए ग्लै ए म्लै ए, अत्र आत्वे सति ग्ला ए म्ला ए इति भवति। अत्रापि रूपादिदेशः चेत् क्रियते, तर्हि ग्लै इत्यवस्थायां म्लै इत्यवस्थायाम् अत्र द्वितीय अभ्यासाधिकारी सते जिग्ले जिग्ले मिग्ले इति रूपं स्यात्, जग्ले मग्ले इति रूपं न स्यात्। यतोहि अत्र अभ्यासे तत्र ऐकारस्य सत्वात् तत्र
अत्र ह्रस्वादिकार से जिगले मिगले इति रूपम स्यात्। अतः अत्र दोषः यदा रूपातिदेशः नैव क्रियते तर्हि दोषः न भवति। अत्वे सति द्वित्वादिकरे जगले मगले इति रूपं सिद्ध्यति। एवं दिवादिगणे दिद्युषति शुष्यति अत्र दिव धातु शिव धातु अत्र ऊठ भवति छोषूडरुनासिके अत्र सन परे यतो यः दिव धातु सिन् प्रत्यय यदा ऊठ भवति छोषूडनासिके सूत्रेण तर्हि दि उ श इति जायते यण स द्युष इति भवति। अत्र द्वित्वे सति द्युद्युषति इति रूपं सिद्ध्यति। किन्तु यदा अत्र रूपातिदेशः क्रियते तर्हि दि इति स्यात्। दि उ दि इत्यस्य द्वित्वे दिद्युषति सिष्विष्यति इति रूपं भवति। दिद्युषति इति रूपं सुष्युषति इति रूपं न भवितुमर्हेत्। अतः अयम् अत्रापि रूपातिदेशपक्षदोषः। एवं नाम धातु विषये भवनम् इच्छति भवनीयति अत्र भवनीयति इति नाम धातुः यदा सन् प्रत्ययः क्रियते तर्हि सन् सति अत्र भवनीय इत्यत्र भवनी इषति इति रूपं जायते अत्र सन् सति। यतो हि अत्र भवनी इषति भवनीयति इत्यस्य भवनी ईषति इति रूपं भवति। अत्रापि दोषः भवेत्। यतो हि अत्रापि सन् प्रत्यये कृते सति यदा रूपातिदेशः भवति तर्हि भवनी इषति इति रूपम् अत्र न स्यात्। समाद्धेतोः अत्र रूपातिदेशपक्षः विषये तत्र एतेषां प्रतिषेधः वक्तव्यः। भाष्यकारः कथयति एवं तर्हि प्रत्यय इति वक्ष्यामि। प्रत्यय इति वक्ष्यामि तो प्रत्यय इति वक्ष्यामि इत्यस्य किं तात्पर्यम्? अत्र प्रत्यये परि तथा भवति द्वित्वनिमित्ते प्रत्यये परि इति स्यात्। यत्र द्वित्वनिमित्तः प्रत्ययः भवति तस्मिन् परे इति एवं रूपेण तत्र समाधानं कदाचित् कर्तुं शक्यते। तर्हि अत्र दोषः बारितः भवति कदाचन। भाष्यकारः कथि प्रत्ययचित् कृत्ये जन्त नाम धातुषभ्यास रूपम प्रत्ययचित् कृत्ये जंत नाम धातुषभ्यास रूप न सिद्ध्यति। कृति विषये अर्थात कृत धातु विषये एजंत अर्थात जगले मगले इत्यत्र नाम धातु अर्थात तत्र भवन उचित भवनीयम इत्यत्र अत्र अभ्यास रूप सिद्धि न स्यात्। दिवादयः एके परिहृतः केवलं दिवादि विषये केवल तत्र परिहारः भवितुम् अर्हति। तो एवं तर्हि भाष्यकारः कथयति एवं तर्हि द्विवचन निमित्ते अचि अजादेशः स्थानिवत् वक्ष्यामि इति। अर्थात द्वित्व निमित्ते अचि परे यह अजादेशः सस्थानिवत् भवति। तो अस्मिन् पक्षे जगले इत्यस्य परिहारः भवति। अत्र द्वित्व निमित्तकः अत्र भवति। तर्हि अत्र तत्र दुर्वचन निमित्ते अत्र अजादेशस्य स्थानिवत् भावः भवति। तो द्वित्व निमित्ते अचि परे यह अजादेशः यः अच स्थानिकः आदेशः स स्थानिवत् भवति। तो अत्र जगले इत्यत्र परिहारः कथं भवति? यतो हि अत्र अचकीर्तत इत्यत्र यत् इत्त्वं तत्र णिच् निमित्तकं वर्तते। णिच् तत्र द्वित्व निमित्तं नास्ति समाध्येतुः अत्र न प्रवर्तते। अत्र विचारः भवति स तर्हि निमित्त शब्दः उपादेयः अर्थात किं निमित्त शब्द द्वित्व निमित्ते अचि परे एवं रूपेण त निमित्त शब्दस्य उपादानं करणीयं वा? किन्तु सूत्रे निमित्त शब्दस्य उपादानं नास्ति।
तर्हि निमित्त शब्दस्य उपादानस्य अभावात् अत्र द्विर्वचन निमित्ते अचेत द्विर्वचन निमित्ते इति अर्थः कथम् आगच्छेत्? यतो हि नहि अंतरे निमित्त शब्द निमित्तार्थो गम्यते, न तो सूत्रे तस्य निमित्त शब्दस्य चर्चा वर्तते, न एतस्मात् सूत्रात् पूर्वां ये तत्र पूर्वे ये यानि सूत्राणि सन्ति तत्रापि निमित्त शब्दस्य तत्र उल्लेखः नास्ति येन अनुवृत्तिः स्यात्। तर्हि कथं निमित्त शब्दं विनैव अर्थे तत्र निमित्तार्थः गृहीतः स्यात् इति कश्चन तत्र प्रश्नः भवति। तस्मिन् विषये भाष्यकारः समादधाति एवं नास्ति, यत् निमित्त शब्दस्य उपादानादेव निमित्तार्थस्य ज्ञानं भवितुमर्हेत्। इत्थमपि लोक व्यवहारे दृश्यते निमित्त पदस्य अनुपादानेपि निमित्तार्थः गम्यते। तद् यथा दधि त्रपुषं प्रत्यक्षो जरः, अर्थात् दधि सेवनेन त्रपुः सेवनेन तत्र प्रत्यक्ष दधि त्रपुषं प्रत्यक्षो ज्वरः, साक्षात् ज्वरः भवति। एतस्य किं तात्पर्यम्? अर्थात् दधि सेवनेन त्रपुः सेवनेन ज्वरस्य संभावना भवति, तेन ज्वर निमित्तत्वं तस्य गम्यते। दधि त्रपुषं प्रत्यक्षो जरः इति वाक्ये निमित्त शब्दस्य उपादानं नास्ति, तथापि ज्वर निमित्तं दधि त्रपुषम् इत्यर्थस्य ज्ञानं स्वत एव जायते। एवं द्विर्वचने चिति सूत्रेपि यद्यपि अत्र निमित्त शब्दस्य उपादानं नास्ति, तथापि अत्र तस्य अनुपादानेपि द्विर्वचन निमित्ते अचिपरे अजादेशः स्थानिवद् भवति इति अर्थः वक्तुं शक्यते। एवमेव नड्वलोदकं पादरोगः इति वाक्यं वर्तते। नड्वलोदकं पादरोगः, अर्थात् नड्वलोदक सेवनेन पादरोगः भवति। तो अत्र पादरोग निमित्तं नड्वलोदकं स्वतः एव गम्यते निमित्त पदानुपादानेपि। एवं आयुर्घृतम् उच्यते। तो आयुर्घृतं न भवति, अपितु आयुर्निमित्तं घृतं भवति। एवं निमित्त पदस्य अनुपादानेपि एवं भूतेषु स्थलेषु निमित्तार्थस्य प्रतीतेः सत्त्वात् द्विर्वचनेति सूत्रेपि निमित्तस्य अर्थस्य ज्ञानं स्वतः एव भवितुमर्हति, अर्थात् निमित्त पदानुपादानेपि भवितुमर्हति इति ज्ञेयः। एवमपि न ज्ञायते कियन्तमसौ कालं स्थानिवद् भवति इति। नहीं एवं तत्र किंचित तत्र अवशिष्टः वर्तते, कथयामि तावत्, क्षम्यताम्। तत्र अथवा अकारो मत्वर्थीयः द्विर्वचनम् अस्मिन् अस्ति सोऽयं द्विर्वचनः, अर्थात् द्विर्वचन इत्यत्र मत्वर्थीयः अकार अर्षादिभ्यो अच् इति सूत्रेण अत्र मत्वर्थीयः अकार प्रत्ययः। द्विर्वचनम् अस्ति, अस्मिन् असौ द्विर्वचनः, तस्मिन् द्विर्वचन इति। एवं रूपेण अत्र द्विर्वचन निमित्त इत्यस्य अर्थ ज्ञानं स्वतः एव स्यात्, तेन न कश्चन दोषः। तदा उच्यते एवमपि न ज्ञायते कियन्तम् असौ कालम् स्थानिवद् भवति। अर्थात् अत्र एकत्वात् द्विर्वचन शब्दस्य तस्य अज विशेषण उपयुक्तत्वात् कालस्य अवधारणं नास्ति। कियत् कालं कस्मिन् समये सः स्थानिवद् भवति एव रूपेण, अर्थात् द्विर्वचन विधान समये एव तत्र भवति अथवा अन्यत् समये भवति इत्यस्मिन् विषये तत्र चर्चा। अर्थात् अत्र यः स्थानिवद् भावः भवति अनेन सूत्रेण, तो द्विर्वचन विधान समये भवति या तत्र द्विर्वचन पश्चात् भवति, किं तस्य स्वरूपम्, अर्थात् कस्मिन् समये अत्र स्थानिवद् भावः भवति।
यदि दुर्वचन समय एव स्थानिवद् भावः तर्हि चक्रुतुः इत्यत्र इत्यस्य सिद्धिर्न स्यात्, पुनः यणादेशापत्तिः स्यात्। एवं तत्र एतस्मिन् विषये भाष्यकारः कथयति यः पुनराह दुर्वचने कर्तव्ये इति कृते तस्य दुर्वचने स्थानं न भविष्यति चेत् इति दुर्वचने कर्तव्ये स्थानिवद् भवति इति उच्यते इति तर्हि कृते तस्य स्थानिवद् न भवति, अर्थात् यदा दुर्वचनं भवति तदा स्थानिभावः न भवति। तात्पर्यं किं जायते यत् स्थानिवद् तत्र दुर्वचनात् प्राक् एव स्थानिभावः भवति। एवं तर्हि प्रतिषेधः प्रकृतः सः अनुवर्तिष्यते। अत्र उच्यते चेत् एवं क्रियते तर्हि अत्र प्रकृतः यः प्रतिषेधः तस्य अनुवृत्तिः स्यात्। क्व प्रकृतः अर्थात् प्रकरणे कुत्र वर्तते, अर्थात् न दुर्वचन इति सूत्रात् नकारस्य अनुवृत्तिः स्यात्। दुर्वचन निमित्ते अचि अजादेशो न भवति इत्येवम् अर्थः स्वीकृतः स्यात्। अयमेव अर्थः एतस्य कौमुदी ग्रन्थे उल्लिखितः वर्तते यद्वित्त निमित्ते दुर्वचन निमित्ते अचि परे अजादेशो न भवति। एवं रूपेण यस्य चर्चा अस्माभिः पूर्वं कृता आसीत्। किन्तु भाष्यकारः कथयति एवमपि न ज्ञायते कियन्तम् असौ कालम् आदेशो न भवति इति। अर्थात् अस्मिन् समयेपि एतत् ज्ञानं न भवति कियन्तं कालम् असौ आदेशो न भवति, अर्थात् तत्र आदेशः कियन्तं कालं न भवति। तत्र उच्यते यः पुनः द्विवचने कर्तव्यते इति कृते तस्य दुर्वचने अजादेशो भविष्यति। अर्थात् दुर्वचने यदा दुर्वचने कर्तव्येत्युच्यते तर्हि कृते दुर्वचने अर्थात् यदा दुर्वचनं भवति तदा अजादेशः भविष्यति। यथा अत्र चक्रुति अत्र क्रि अतुस् इति वर्तते, अत्र दुर्वचने कृते अर्थात् द्वितीये कृते क्रि क्रि च क्रि अतुस् अत्रिगेण भविष्यति, तत् सर्वथा तस्य निषेधः न भवति इत्यर्थः। एवं दुर्वचनम् अत्र सिद्ध्यति, एवं विचारः अत्र सञ्जातः। पुनः अत्र भाष्यकारः एतस्मिन् विषये कथयति कथं पुनः एकेन यत्नेन उभयं लभ्यम्, अर्थात् दुर्वचने इति सूत्रम् द्वितीयनिमित्ते अचि परे अजादेशो न स्यात्, द्वितीये कृते अजादेशो स्यात् इति एकेनैव दुर्वचने च इति सूत्रेण तत्र उभयस्य ज्ञानं कथं स्यात्, यतोहि अत्र विरुद्धता वर्तते अर्थयोः। विरुद्धतात् अनयोः अर्थयोः एकेन दुर्वचन इति सूत्रेण कथम् उभयोः तत्र उपादानं भवति। भाष्यकारः कथयति लभ्यम् इत्याह, अर्थात् तस्य ज्ञानं तस्य लाभः भवितुमर्हति। कथम् एक शेष निर्देशात्, अत्र एक शेष निर्देशः वर्तते। एक शेष निर्देशः दुर्वचनं च इति दुर्वचनम्। यद्यपि एक शेष स्वीकारे तर्हि दुर्वचनं च इति दुर्वचने इति स्यात्। दुर्वचनम् इति भाष्यकारः कथयति दुर्वचनं च इति दुर्वचनम्। यथा रामस्य रामश्चित् रामो भवति, ज्ञानं च इति ज्ञाने भवति, तर्हि दुर्वचनं तद् दुर्वचनम् इति कथं स्यात्, दुर्वचने इति स्यात्। भाष्यकारः कथयति दुर्वचने दुर्वचनम् इति। किम् एतस्य तात्पर्यम्? तत्र अत्र एकवचनं कथं स्यात्, तथा च अत्र सह विवक्षायाम् एक शेषः भवति। अत्र कथम् अत्र तथा स्यात्? अत्र भाष्यकारः यत् प्रतिपादयति तस्मिन् विषये कैयटः किञ्चित् तत्र विचारयति। कैयटः कथयति सह विवक्षाभावेऽपि सर्ववर्णित्येक शेषः संज्ञा परिभाषा वल्लक्षणाङ्गत्वात् तस्येति प्रागेकृतम्। संज्ञा परिभाषा वल्लक्षणाङ्गत्वात् विभक्तं तयोश्चैक शेष विधानात् अप्रातिपदिकाच्च दुर्वचनाभावः। तो विभक्तं तयोश्चैक शेष विधानात्,
अर्थात अत्र द्विर्वचनम च विभक्त्यन्तस्यैव अत्र एक शेषः। केवलं प्रातिपदिकस्य एक शेषः नास्ति। प्रातिपदिकस्य एक शेषः चेत् स्यात् तर्हि द्वितीयविवक्षायाम् अत्र द्विर्वचनं स्यात्। यथा ज्ञानं च ज्ञानं च इति ज्ञाने इति भवति, पुस्तकं च पुस्तकम् इति पुस्तके इति भवति। किन्तु अत्र द्विर्वचनम् इति विभक्त्यन्त शब्दः, तस्य अत्र द्वित्वं क्रियते, तदनन्तरम् एक शेषः क्रियते, तर्हि अत्र द्विर्वचनम् इत्येव अवशिष्यते। तस्मात् तत्र विभक्ति प्रयोगः एव न विभक्त्यन्तत्वात् फलतः अत्र द्विर्वचनम् इति रूपं सिद्ध्यति इति एतस्य तात्पर्यं कैयटः तत्र प्रतिपादयति। विभक्त्यन्तयोः चैकशेष विधानात् अप्रातिपदिकत्वाच्च द्विवचनाभावः। एकं समाधानं अपरं समाधानं कथयति। अथवा एकशेषेण समान फलत्वात् तन्त्रम् आवृत्तिर्वा लक्ष्यते। मदीयं कथनं यद् वर्तते यत् अत्र एक शेष इति पदेन अत्र तन्त्रम् एव गृह्यते, तन्त्रमेव अत्र वर्तते। तो तन्त्रत्वेन एक वचनं तथा भवितुम् अर्हति, तत्र तन्त्रत्वेन तद् द्विवचनत्व न भवति। सकृति चरितस्य बहुर्थबोधकत्वं तन्त्रत्वम्। तेन अतएव कैयटः अथवा इत्यनेन एक शेषेण समानफलकत्वात् तन्त्रम् आवृत्तिर्वा लक्ष्यते। तन्त्रं क्रियते अथवा आवृत्तिः क्रियते। तो उच्चारणे तन्त्रः, तन्त्रं, बोधे आवृत्ति एवं तन्त्रम् आवृत्तिर्वा लक्ष्यते इत्यर्थः। अग्रे तत्र अपरं दूषणं दीयते। अत्र रूपाधिदेश पक्ष नहीं, तत्र एतत् सूत्र विचार्य तो तत्र सूत्र कथम तत्र द्विवचनं भवति। अत्र यद्यपि प्रसंगात् रूपाधिदेशस्य भवति, रूपाधिदेश विषये एव अयं विचारः प्रचलति। तत्र जगले वगले इत्यत्र एव रूपेण तत्र उच्यते द्विर्वचन निमित्तेचि स्थानिवति चेर्णौ स्थानिवत् वचनम्। अर्थात द्विर्वचन निमित्ते अचि स्थानिवत् इति चेत् उच्यते तर्हि णौ स्थानिवत् भावः अर्थात णी परे स्थानिवत् भाव कथनीयः। कथम्? अवनुनावइषति, अवचुक्षावइषति। अत्र किं वर्तते? अत्र अवपूर्वक अवनुनावइषति। हाँ, तो अवचुक्षावइषति इति एतत् स्वरूपं वर्तते। तो अत्र द्विवचनेचि स्थानिवत् णौ स्थानिवत् स्यात्। तो अत्र एवमस्ति। अवपूर्वक अत्र णु धातुः वर्तते, अवपूर्वक क्षु धातुः वर्तते। अत्र णिच् प्रत्ययः तस्य णि इत्यस्य चङ्वत् भावात् तत्र द्वित्वं भवति। तेन अवनुनावि इति भवति। णि इति तत्र वृद्धौ सत्या, तो अनुनावि अवचुक्षावि इति भवति। अत्रापि अनेन तत्र सन् प्रत्ययः क्रियते। तो सन् प्रत्यय कृते सति अत्र द्वित्वं भवति। द्वित्वे सति अत्र तत्र इडागमः अत्र द्वित्वं भवति। तेन अनुनावइषति अवचुक्षाविशति। नहीं एवं नास्ति, एवमस्ति। तत्र विचारः तत्र अशुद्धः सञ्जातः। पुनः कथयामि, आचार्याः शृण्वन्तु। अवपूर्वक णु धातुः, अवपूर्वक क्षु धातुः। अत्र णिच् प्रत्ययः तत्र गुणाधिकारे सते अनुनावयति अवक्षावयति इति भवति। अत्र सन् प्रत्ययः क्रियते, तो अवनावि स
अवक्षाविस्स अत्र पुनः अत्र द्वित्वं भवति संज्ञको इति सूत्रेण तत्र नौ इति द्वित्वं भवति अभ्यासकार्ये सति अनुनावि अवचक्षावीश तत्र सन प्रत्ययं तत्र आर्धातुकं मत्वा तत्र आर्धातुकस्य भवति इडागमो भवति णी घटकः अत्र इकारः तस्यापि तत्र गुणे अयादेशे कृते सति अनुनावयिषति अवचुक्षावयिषति इति रूपं भवति अत्र रूपातिदेशः चेत् क्रियते तत् अत्रापि द्वित्वनिमित्ते अच् भवति अत्र तत् दुर्निमित्ते अच् स्थानिवति इति चेत् णौ अस्थानिवत् भावः भवति तणौ अस्थानिवत् भावः स्यात् णौ अस्थानिवत् भावे कृते सति अत्र एव एतस्य रूपस्य स्थितिः न भवितुमर्हेत् तत् नु इत्यस्य ग्रहणं स्यात् इति अयं दोषः तर्हि तस्य दोषस्य निवृत्तये दुर्वचन निमित्ते अच् स्थानिवत् चेत् णौ स्यात् स्थानिवत् वचनम् अस्य तस्य प्रतिषेधः कर्तव्यः अर्थात् एतद् वाक्यं यद् वक्तव्यं तस्य विधानाय उच्यते न वक्तव्यः कथम ओह पुयण जिषु वचन ज्ञापकं नवस्थानि भावस्य अर्थात ओह पुयण जपरे इति यत् सूत्रं वर्तते तद् ज्ञापयति अत्र आचार्य भवति नवस्थानि अर्थात णौ परेपि स्थानि भावः भवति तेन अत्र दोषः न भवति यदेतत् ज्ञाप्यते अच कीर्तत् अत्रापि प्राप्नोति अर्थात अत्रापि दोषः स्यात् तर्हि कर्ते तुल्य जातीय कस्य ज्ञापकम् अर्थात अत्रापि णौ परे एव स्थितिः वर्तते अतः अत्रापि स्थानित भावस्य स्थितिः भवितुमर्हेत् यतोहि अत्र तुल्यजातीयकत्वं वर्तते प्रश्नः भवति कः तुल्यजातीयः तो यथा जातीयकः पुण्यजयः अर्थात पुण्यजयः पुण्यजयः एतेषां यादृशं स्वरूपं वर्तते तथैव अच् कीर्तत् इत्यापि वर्तते प्रश्नः भवति अत्र पुण्यजयः कथन जातीयकाः सन्ति कथन जातीयकाश्चैते तर्हि कहते अवर्णपराः इति वर्तन्ते अवर्ण अर्थात् चङ् परः यः अवर्णः भवति तादृशी स्थितिः यत्र भवति तत् अच् कीर्तति तत्र अत्रापि चङ् वर्तते तो अवर्णपराः इति वर्तते तर्हि अत्र समाधानं तथा भवितुमर्हेत् पुयणजिषु वचनं ज्ञापकं णौ स्थानिवद्भावस्य इति विषये तर्हि प्रश्नः भवति तर्हि जगले मगले एतस्य समाधानं कथं स्यात् तदा उच्यते अनैमित्तिकम् आत्मम् शीति तु प्रतिषेधः अर्थात यत् आत्मं भवति कमपि निमित्तम् आदाय न भवति तो परनिमित्ताजादेशः इति न भवति तो अजादेशस्य परनिमित्तत्वाभावात् तत्र न दोषः तो एवं रूपेण एतादृशः विचारः अत्र सञ्जातः तो अधुना यावत् यः विचारः अत्र सञ्जातः केवलम् अयमेव विचारः आगतः यत् एतस्य सूत्रस्य विषये कथं भूतः अतिदेशः स्वीकरणीयः कार्यातिदेशपक्षः स्वीकरणीयः आहुषित तत्र रूपातिदेशः पक्षः स्वीकरणीयः रूपातिदेशपक्षः स्वीकारे को दोषः तत्र कार्यातिदेशपक्षः स्वीकारे कः दोषः अथ च एतस्य सूत्रस्य अर्थः कः स्यात् अत्र द्वित्वनिमित्तेच परे अजादेशो न स्यात् इति अर्थः स्यात् अथवा द्वित्वनिमित्ते अचि परे अत्र स्थानिवद्भावः स्यात् अयम् एतस्य सूत्रस्य अर्थः स्यात् एवं भूतः विचारः अत्र सञ्जातः यद्यपि सामान्यरूपेण भाष्यकारः द्वित्वनिमित्ते अचि परे अजादेशः स्थानिवः स्यात् अयमेव अर्थः भाष्यकारेण स्वीकृतः वर्तते तथापि भाष्यकारः तम अपि सूत्रार्थं तत्र प्रदर्शितवान् यद्द्वित्वनिमित्तेच परे अजादेशो न स्यात् तो अयम् अर्थः तत्र न पदानि सूत्रेण न इत्यस्य अनुवर्तनं विधाय स्थानिदादेशो नल विधाः इत्यत्र आदेशस्य अनुवृत्ति विधाय तादृशः अत्र एवम् अर्थः अत्र क्रियते अत्र एतस् सूत्रस्य प्रयोजन विषये तत्र विचारः भवति कानि पुनः अस्य योगस्य प्रयोजनानि अस्य योगस्य नाम द्विर्वचने इति सूत्रस्य कानि प्रयोजनानि सन्ति यतो हि प्रयोजन सिद्धे एव सूत्राणां सार्थकता सिद्ध्यति
यदि एतस् सूत्रस्य प्रयोजनं किमपि विद्यते तर्हि एतत् सूत्रस्य प्रयोजनं भवति, नास्ति चेत् तर्हि एतत् सूत्रम् अपि प्रत्याख्यातं स्यात्। अत्र उच्यते कानि पुनः अस्य योगस्य प्रयोजनानि? पपतुः पपुः, तत्सतुः तस्थुः, जग्मतुः जग्मुः, आटिटत् आशिषत्, चक्रतुः चक्रुः एवं रूपेण। अर्थात यत्र कुत्रापि धातोः द्वित्व निमित्ते अचि परे यह कश्चन आदेशः पूर्वं प्रवर्तते द्विर्वचनात् तानि सर्वाणि एतस्य उदाहरणानि भवितुम् अर्हन्ति। यत्र पपुतु यत्र पा अतुस् इत्यवस्थायाम् अत्र आकारस्य पा घटकस्य आकारस्य लोपस्य प्राप्तिः एवं स्था गति निवृत्ते धातुः अपि तथैव स्थितिः वर्तते। जग्मुतिः तत्र गम धातुः अतुस् इत्यवस्थायाम् अत्र उपधा लोपस्य स्थितिः वर्तते। आटिटत् इत्यत्र तत्र णि लोपस्य स्थितिः वर्तते। चक्रुतुः इत्यत्र यणादेशस्य स्थितिः वर्तते। अतः एतेषां सर्वेषां द्वित्वात् पूर्वं निषेधाय अथवा तत्र एतेषु कृतेषु तत्र स्थानित भावाय एतत् सूत्रम् आवश्यकं भवति। तत्र उच्यते यथा पपुतुः पपुः, तत्सतुः तस्थुः। अत्र आतो लोपिश्च इत्यनेन आकारस्य लोपस्य अत्र प्राप्तिः तत्र द्वित्वात् पूर्वं भवति चेत् प्रवर्तते तदा स्थानिवद्भावात् अत्र रूपातिदेशात् पा इत्यस्य द्वित्वे पपतुः पपुः, स्था इत्यस्य द्वित्वे तत्सतुः तस्थुः इति भवति। अथवा अत्र द्वित्वात् पूर्वम् एतेषां निषेधः भवति तदापि द्वित्वे सति पपतुः पपुः तत्सतुः तस्य रूपं जायते। अत्र गम अतुस् गम उस् इत्यवस्थायामपि गमहनघनस इत्यादि सूत्रेण अत्र उबधायाः लोपे सति जग्मतुः जग्मुः इति भवति। अत्र द्वित्वात् पूर्वं लोपश्चेत् भवति तत्र रूपातिदेशात् इत्थं कर्तुं शक्यते। अथवा चेत् निषेधः क्रियते यथा तत्र कौमुद्यां विचारितं वर्तते तद्दृष्ट्या पूर्वं द्वित्वम् अनन्तरम् उबधा लोपः तज्जग्मतुः, तर्हि निषेधः अपि एतस्य कार्यस्य अनेन सूत्रेण भवति। अतः एतत् उदाहरणं भवितुम् अर्हति। आटिटत् आशिषत् इत्यत्र अत्र णिलोप रूपं कार्यं वर्तते। णेर्णिटिति णिलोपः भवति। तो णिलोपः द्वित्वात् प्राक् भवेत्, द्वित्वात् पूर्वं वा भवेत् इति तत्र विचारः भवति। तर्हि अत्र अनेन निषेधात् द्वितीयस्य अनन्तरं णिलोपः क्रियते। तेन आटिटत् आटिटत् इति रूपं न सिद्ध्येत्, आटटत् इति सिद्ध्येत्। तो एवं तत्र विचारः न भवति। एवमेव तत्र चक्रुतुः चक्रु इत्यत्र तु यथा पूर्वं प्रतिपाद्यते क्रि अतुस् इत्यवस्थायां क्रि उस् इत्यवस्थायां द्वित्वस्य प्राप्तिर्भवति, यणः प्राप्तिर्भवति। तत्र पूर्वं यणादेशः अनन्तरं रूपातिदेशे पुनः द्वित्वाधिकारे सति चक्रतुः चक्रु इति स्यात्। अथवा कौमुद्यनुसारेण अत्र द्वित्वात् पूर्वं प्रवर्तमानः यः यण् सः निषिध्यते। पूर्वं द्वित्वम् अनन्तरं यण् कार्यं तेन चक्रतु चक्रुति सिद्ध्यति। तो एतानि सर्वाणि इत्थम् उदाहरणानि भवितुमर्हन्ति। अतः भाष्यकारः प्रदत्ति आलोपधा लोपणि लोपयणादेशेषु कृतेषु अनच्त्वात् दुर्वचनं न प्राप्नोति स्थानिवद्भावात् भवति। तो स्थानिवत् भावेन एतेषां समाधानं भाष्यकारेण दत्तं। कौमुद्यनुसारेण पूर्वं द्वित्वे कर्तव्ये एतेषाम् अचस्थानिकादेशानां तत्र निषेधात् तत्कार्यं न भवति इति क्रियते। भाष्यकारः कथयति नैतानि सन्ति प्रयोजनानि, यानि प्रयोजनानि भवतः प्रदर्शितानि तानि न सन्ति। कथं? पूर्ववृत्तिषेधेनापि एतानि सिद्ध्यन्ति। यथा परविप्रतिषेधः भवति तथा पूर्ववृत्तिषेधः भवति। तो पूर्ववृत्तिषेधेन अत्र एतानि कार्याणि पूर्वं भवन्ति। नैतानि प्रयोजनानि पूर्ववृत्तिषेधेन एतानि सिद्ध्यन्ति। अर्थात् एतानि कार्याणि पूर्वं प्रवर्तन्ते अनन्तरं तत्र रूपातिदेशे कृते सति एतेषां तत्र स्वरूपं स्यात्। अर्थात् किम् अत्र स्यात्?
अर्थात अत्र नैतानि सन्ति पूर्वविच्छेदेनापि एतानि सिद्ध्यन्ति। तो किं स्यात् अत्र अर्थात पूर्ववृत्तिषेधेन अत्र पूर्वं द्वितीय स्यात् अनन्तरम् एतानि कार्याणि भवन्ति। अतः एतस्य सूत्रं तत्र एतस्य सूत्रस्य एतानि उदाहरणानि न भवितुमर्हन्ति। यतो हि अत्र द्वितीयस्य प्राप्तिः भवति, आल्लोपादि कार्याणां प्राप्तिर्भवति। पूर्ववृत्तिस्यात् पूर्वं पपतुः पपुतः इत्यत्र आकारस्य लोपः, जग्मतुः जग्मुः इत्यत्र उपधा लोपः, आटिटत् आशिषत् इत्यत्र पूर्वं तत्र द्वित्वं भवति। नहीं तत्र द्वित्वात् पूर्व तत्र णिलोपात् पूर्वं द्वित्वम्। एवं तत्र चक्रुतुः चक्रुः तत्र तत्र यणादेशात् पूर्वं द्वित्वम्। तो सर्वत्र पूर्वं कार्यं भवति। पपुतुः पपुतः इत्यत्र तत्र द्वित्वस्य अनन्तरं तत्र आकारस्य लोपः, जग्मतुः जग्म इत्यत्र द्वित्वस्य अनन्तरं तत्र उपधा लोपः, आटिटत् आशिषत् इत्यत्र द्वित्वस्य अनन्तरं णिलोपः, चक्रतुः चक्र इत्यत्र द्वित्वस्य अनन्तरं तत्र यणादिकार्यं भवति। अतः दोषः न भवति इति तात्पर्यम्। कथं पूर्वसिद्धेन एतानि कथं सिद्ध्यन्ति तत्र उच्यते। वक्ष्यति हि आचार्यः द्विवचनं यणया वाया वादेशाल्लोपोपधालोपणिलोप किकिनोरुत्वेभ्यः। अग्रे तत्र एतद् वार्तिकं भाष्यकारेण पठितं वर्तते। यण अय अव आय आव आदेशात् लोप उपधालोप नहीं आलोप आकारस्य लोपः, उपधालोपः, णिलोपः, किकिनोः उत्तेभ्यः एतेभ्यः कार्येभ्यः इत्येभ्यः कार्येभ्यः प्राक् दुर्वचनं भवति। तेन एतानि पूर्वविप्रतिषेधः। कथं पूर्व दुर्वचनं पूर्वं भवितुमर्हेत्? तर्हि पूर्वविप्रतिषेधेन। अतः एतत्सूत्रस्य दुर्वचने इत्यस्य एतानि उदाहरणानि पठितानि तत्र न आवश्यकानि। तो सः पूर्वविप्रतिषेधो न पठितव्यो भवति। अतः पूर्वविच्छेदस्य इत्यस्यपि आवश्यकता न भवति, अनेन वचनेनैव सिद्ध्यति। तो अत्र प्रश्नः भवति यत् भवता अत्र समाधानद्वयं दत्तम्। यत्र पूर्वं समाधानं वर्तते द्विर्वचनेच इति सूत्रेण तत्र तत्र स्थानिवद्भावस्य, अपरं समाधानं दत्तं वर्तते पूर्वप्रतिषेधेन एतानि कार्याणि एतेभ्यः कार्येभ्यः प्रागेव दुर्वचनं भवति, पूर्वप्रतिषेधेन अनन्तरम् एतानि कार्याणि भवन्ति। तर्हि अत्र विचारः भवति कः पक्षः उचितः। स्थाने भावः पक्षः उचितो वा वर्तते, पूर्वप्रतिषेध पक्षो वा उचितो वर्तते। भाष्यकारः अत्र विचारयति यतो पूर्वप्रतिषेधस्य या परिकल्पना वर्तते सा तत्र प्रयोग सिद्ध सामर्थ्यात् तादृशी परिकल्पना। यतो हि सर्वत्र पूर्वप्रतिषेधस्य कथनं नास्ति, इष्टस्थले पूर्वप्रतिषेधः स्वीक्रियते। अन्यथा विप्रतिषेधं परं कार्यम् इति सूत्रेण परविप्रतिषेधस्यैव चर्चा सर्वत्र वर्तते। किन्तु क्वचित् इष्टस्थलेषु यथा नुमचिर पुंवद्भाव नुमचिर त्रिज्भाव पूर्वप्रतिषेधेन तत्र केषुचित् स्थलेषु पूर्वप्रतिषेधस्य चर्चा वर्तते, किन्तु सर्वत्र परिविप्रतिषेधस्यैव परिकल्पना वर्तते। अतः तत्र भाष्यकारः अत्र समादधाति स्थानिवद्भाव एव ज्यायान्। अर्थात दुर्वचने इति सूत्रेण यः अत्र स्थानिवद्भावः भवति स एव पक्षः अत्र उचितः वर्तते इत्यर्थः। औदादेशस्य तत्र पूर्वप्रतिषेधे सत् इदं वक्तव्यः। यतो हि पूर्वप्रतिषेधपक्षः स्वीक्रियते तर्हि औत ओत आदेशस्य उद्भवति
चूटूतु शरादेरभ्यासस्य इत्यस्य वचनस्य अवश्य कथनीयता स्यात् तत्तत् प्रयोग सिद्धये। अतः एतत् सूत्रम तत्र स्थानिवद्भाव पक्षः एव उचितः वर्तते, पूर्वनिषेध पक्षः उचितः न वर्तते। फलतः एतानि सर्वाणि एतस्य सूत्रस्य प्रयोजनानि भवितुम् अर्हन्ति। तदा प्रश्नः भवति, पूर्वनिषेध पक्षे भवान् कथयति यत् औदोदोदादेशस्य उद्भवति चुटुतु शरादेरभ्यासस्य इति पक्षः स्वीकरणीयः स्यात्। तत्र प्रश्नः भवति, किम् एतस्य वाक्यस्य स्वीकारः स्थानिवद्भाव पक्षे न वा भवेत्? भाष्यकारः कथयति, ननु च त्वयापि इत्थं वक्तव्यम्, अत्रापि इत्थं त्वयापि करणीयं भवति। तत्र उच्यते परार्थं मम भविष्यति, अर्थात एतत् कार्यं मया यत् क्रियते तत् परार्थं भवति। कथं? सन्यतः इत्येव भवति, अर्थात सन्यतः इत्येतेन इत्थं भवति। तो सन्यतः इति सूत्रं वर्तते, तेन भवति। अत्र तु पृथक् तत्र वाक्यस्य परिकल्पना के लिए सन्यतः इति वाक्यं तु स्वीकृतं भवति, अर्थात तत्र परार्थनाम इत्वार्थं प्रसंगात् ज्ञापकं वर्तते। तत्र ममापि तर्हि उत्तम परार्थं भविष्यति। तत्र पूर्वनिषेधः कथवादी कथयति कि ममापि तर्हि उत्तम यत् तत्र परार्थं भविष्यति। तदा उच्यते इत्त्वमपि त्वया वक्तव्यम्, अर्थात इत्त्वमपि त्वया स्वीकरणीयं सेते यत् समानाश्रयं तदर्थं यथा उत्पीपविशते संयविशति एवं रूपं तत्र आवश्यकं वर्तते। तस्मात् स्थानिवत् इत्येष एव पक्षः ज्यायान् भाष्यकारः प्रतिपादयति। तो अनया भाष्यरीत्या द्विर्वचने इति सूत्रस्य द्वित्वनिमित्ते अचिपरे स्थानिवद् भावो भवति इत्येव इत्यस्य सूत्रस्य अर्थः वर्तते। किन्तु सामान्य रूपेण द्वित्वनिमित्ते अचिपरे अजादेशो न स्यात् इति पक्षेपि तत्र कार्यं तत्र प्रयोगाणां सिद्धिर्भवति। तो स्थानिवद्भावः भवति इति पक्षेपि तत्र उदाहरणानां तत्र सिद्धिः जायते। तत्र तत्र अजादेशः न स्यात् इति पक्षेपि तत्कार्यं सिद्ध्यते। किन्तु भाष्यकारदृष्ट्या अयमेव पक्षः अर्थात् अत्र द्वित्वनिमित्ते परे अजादेशो द्वित्वनिमित्ते परे स्थानिवद्भाव अजादेशः स्थानिवद्भावं लभते स्थानिवद्भवति इत्येव पक्षः इत्येव एवं रूपेण एतत् सूत्रस्य तत्र विचारोऽपि सम्पूर्णः सञ्जायते। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।